मॉडर्ना इति कोविड-19 सूच्यौषधस्य आपत्प्रयोगाय अनुमतिः स्वास्थ्यमन्त्रालयेन कृता घोषणा। देशे साम्प्रतं सूच्यौषधचतुष्टयम् उपलप्स्यते। महिलानां कृतेपि सूच्यौषधं पूर्णतया सुरक्षितम्। देशे अद्यावधि 33 कोटि लाभार्थिनः सूच्यौषधानि प्राप्तवन्तः। कोरोना प्रकरणेषु अनुदिनम् उपचितिः 2,100 दिनानन्तरं 40,000तोपि न्यूनानि नवानि दैनिकप्रकरणानि पुष्टिङ्गतानि। सक्रियप्रकरणानि अपचीय भूयोपि 6,250,000 स्वस्थतामितिः 96.87 परिमिता। अमेरिकीयेन प्रतिनिधिसभया भारतस्य सहायतायै पारितः प्रस्तावः कोविड-19 विरुद्धे संघर्षे भारतस्य करिष्यति सहायताम्। महामार्याः वैश्विकसमाधानाय भारतस्य फार्मा उद्योगः महत्वपूर्णः भागत्वेन कथितः। यूरो कप स्पर्धायाम् इंग्लैंड दलेन जर्मनी वृन्दं 2-0 अंकान्तरालेन पराजितम्। उपान्त्यचक्रे स्थानम् अधिगतम्। तत्रैव यूक्रेन दलेन स्वीडन वृन्दं पराजित्य निर्णायकचक्रे प्रविष्टवत्। प्रवर्तमान विम्बल्डन स्पर्धायाः प्रथमे क्रमे एव अमेरिकायाः महिला टेनिस क्रीडिका सेरेना विलियम्स व्रणितवती। स्पर्धातः बहिः भूता सा। अभिवादये, अहमस्मि लता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे। अस्मिन् अथ वार्ताः। देशे एकस्य अतिरिक्तस्य कोरोना सूच्यौषधेः आपत्प्रयोगस्य कृते अनुमतिः प्रदत्ता। मॉडर्ना इति सूच्यौषधेः अनुमतेः अनन्तरं साम्प्रतं देशे 4 सूच्यौषधीनां प्रयोगः भवितुम् अर्हति। ध्येयं यत् विश्वे सर्वाधिकं सूच्यौषधीकरणं भारते प्रवर्तते। बालेभ्यः सूच्यौषधस्य प्रदानाय अपि कार्यं प्रचलति। स्वास्थ्यमन्त्रालयेन सूचितं यत् विशेषज्ञैः गर्भवतीनां स्त्रीणां कृतेपि कोविड सूच्यौषधेः प्रयोगस्य अनुशंसा कृतास्ति। स्वास्थ्यमन्त्रालयान्तर्गते विचाराधीनमिदं प्रकरणम् अस्ति। अथ शीघ्रमेव निर्देशाः विज्ञापयिष्यन्ते। सूच्यौषधेः क्षमताम् अभिवर्धयितुं सिपलायाः मॉडर्ना इति सूच्यौषधेः आपत्प्रयोगस्य घोषणां कुर्वन् नीति आयोगस्य सदस्यः डॉक्टर वी.के. पॉलः उक्तवान् यत् सूच्यौषधाभियाने अद्यावधि 33 कोटितोप्यधिकाः औषधयः प्रयुक्ताः। तत्रैव दिल्लीस्थिते अखिल भारतीयायुर्विज्ञानसंस्थाने बालेषु सूच्यौषधेः परीक्षणं क्रियते। देशे सूच्यौषधेः नूतननीत्यनुसारं प्रतिदिनं 8.8 57 लक्षमितयः सूच्यौषधयः प्रदीयन्ते। अद्यावधि 33 कोटि लाभार्थिनः सूच्यौषधानि प्राप्तवन्तः। New drug permission has been granted to Moderna. This is the first internationally developed vaccine for which now such permission exists today, and as I said, this new drug permission for restricted use, which is the other name for emergency use authorization, is now in operation, and this potentially opens up a clear possibility, clear likelihood of this vaccine being imported into India. भारते कोरोना प्रकरणेषु प्रतिदिनम् अल्पता दृश्यते। परिणामस्वरूपं सक्रियप्रकरणानि अपि न्यूनानि भवन्ति। स्वस्थीभूतानां मानमपि वर्धते। तत्रैव महामार्याः डेल्टा प्लस वेरिएंट इत्याख्यं प्रकोपं नियन्तुं प्रशासनेन स्वयं दृष्टिः सन्धार्यते। सूच्यौषधप्रयोगाभियानमपि सतीव्रं प्रचलति। विगते अहोरात्रे 55,537 नूतनानि प्रकरणानि समक्षम् आयातानि। साम्प्रतं यावत् भूयोपि 6,66,93 कोटिसंख्याकाः महामारीपीडिताः आरोग्यं प्राप्तवन्तः। इत्थं दैनिकसक्रियप्रतिशतता 2.12 परिमिता अंकिता। गतासु 24 होरासु प्रायः 57,000 संक्रमणपीडिताः स्वस्थीभूताः। एतदनन्तरं स्वस्थता प्रतिशतता समेध्य 96.87 परिमिता संवृत्ता।
सन्तोषदा सूचनास्ति यत् महामारीतः मृत्युम् उपगतानां संख्यापि महती न्यूना सञ्जाता। स्वास्थ्यमन्त्री डॉक्टर हर्षवर्धनः उक्तवान् यत् संक्रमणस्य द्वितीयः प्रकोपः अवसितः इति मननम् इदानीम् उचितं नास्ति। प्रत्युत सूच्यौषधप्रदाने तीव्रतायाः आवश्यकता अस्ति। यावत् शीघ्रं सूच्यौषधं स्वीकरिष्यामः, कोरोना दिशानिर्देशान् पालयिष्यामः, तावत् शीघ्रं महामार्याः उन्मूलनं संभवं भविष्यति। अपने आसपास, अपने परिवार में, अपने कार्यस्थल पर सभी लोग जो 18 साल से ऊपर के हैं उनको वैक्सीन लेने के लिए हम प्रेरित करें। जितनी जल्दी हम वैक्सीन लेंगे और जितना बेहतर ढंग से कोविड अप्रोप्रिएट बिहेवियर हम अपनाएंगे, हम खुद भी अपने प्राणों की अच्छी रक्षा कर पाएंगे और अपने परिवारजन और अपने मित्रजनों को भी कोविड से बचाने में सहयोग कर पाएंगे। केन्द्रीय स्वास्थ्य मंत्रालयेन मशकजनितेषु रोगेषु दिल्ल्याम् एकम् आभासीयोपवेशनम् आयोजितम्। उपवेशनस्य आध्यक्ष्यं केन्द्रीय स्वास्थ्य परिवार कल्याण मंत्री डॉक्टर हर्षवर्धनः अकरोत्। उपवेशने दिल्ल्याः उपराज्यपालः अनिल बैजलः, दिल्ल्याः स्वास्थ्यमन्त्री सत्येन्द्र जैनः, त्रयः दिल्ली नगरनिगमस्य प्रमुखाः आयुक्तः, सर्वेषां जनपदानां जनपदाधिकारिणः मुख्यरूपेण वर्तमानाः आसन्। उपवेशनेऽस्मिन् विशेषरूपेण डेंगू, मलेरिया, चिकनगुनिया सदृशानां रोगाणां चर्चा अभवत्। अस्मिन्नवसरे स्वास्थ्यमन्त्री डॉक्टर हर्षवर्धनः अवोचत् यत् विश्व स्वास्थ्य संघटनस्य विश्व मलेरिया सूचिः प्रकाशितास्ति, यत्र विश्वस्य 11 सर्वाधिक उच्चभारान्विताः देशाः सन्ति, येषु भारतेन सर्वश्रेष्ठं प्रदर्शनं कृतम्। देशस्य राजधान्यै आयोजितेऽस्मिन् उपवेशने उक्तं यत् 22 वर्षपर्यन्तं मलेरिया मुक्तेः लक्ष्यम् उपस्थापितं वर्तते। स्वसमीपं जलसंग्रहो न भवेत्, मशकजनितैः रोगैः आत्मरक्षा कर्तव्या। 3 वर्ष की विश्व स्वास्थ्य संगठन की वर्ल्ड मलेरिया रिपोर्ट में जो दुनिया के 11 सबसे ज़्यादा हाई बर्डन कंट्रीज़ हैं, उसमें भारत ने सर्वश्रेष्ठ प्रदर्शन किया है और पिछले 3 वर्ष में लगभग 83% मॉर्बिडिटी और मॉर्टैलिटी यानी मलेरिया से बीमार होना या उसके कारण मृत्यु होना, इस संख्या में कमी आई है। प्रधानमंत्री नरेंद्र मोदी श्वः अर्थात् जुलाई 1 दिनांके डिजिटल इंडिया उपक्रमस्य लाभार्थिभिः समं संवादं करिष्यति। अयं कार्यक्रमः दृश्यश्रव्यप्रणाल्या प्रातः 11 वादने आयोजयिष्यते। अवधेयं यत् डिजिटल इंडिया उपक्रमस्य 6 वर्षपूर्तिम् अभिलक्ष्य इलेक्ट्रॉनिक्स अथ सूचना प्रौद्योगिकी मन्त्रालयद्वारा अयं कार्यक्रमः समायोक्ष्यते। 15-2000 वर्षे प्रधानमन्त्रिणा अयं कार्यक्रमः आरब्धः आसीत्। ध्येयमस्ति यत् नवभारतनिर्माणपरस्य स्वप्नस्य साक्षात्करणे डिजिटल इंडिया उपक्रमस्य महत्वपूर्णा भूमिका विद्यते, यत्र नागरिकाणां समन्वयस्य संवर्धनं, जनानां सशक्तीकरणं सम्मिलितम् अस्ति। अत्रावसरे केन्द्रीय इलेक्ट्रॉनिक्स सूचना प्रौद्योगिकी मन्त्री अपि उपस्थास्यति। केन्द्रीय गृहमन्त्रालयेन राज्येभ्यः केन्द्रशासितप्रदेशेभ्यश्च पत्रं लिखितमस्ति। अत्र सद्यः गते 28 दिनाङ्के केन्द्रीय स्वास्थ्यमन्त्रालयद्वारा प्रकाशितानां दिशानिर्देशानां पालनपरः निर्देशः प्रदत्तः अस्ति। एतदनु राज्यानि संक्रमणप्रकरणानां संक्रमणस्य प्रतिशततायाः, चिकित्सकीयशय्यायाश्च उपलब्धतायाः स्थितेः समीक्षणम् अनुदिनं कुर्वन्तु। अत्र सौविध्ये न्यूनता स्यात् चेत् सत्वरं तथा उपायान् विदधतु। राज्यानि महामारीतः अत्यधिक दुष्प्रभावितेषु क्षेत्रेषु नियन्त्रणस्य उपायान् आचरन्तु। सुष्ठु प्रबन्धनाय परीक्षणान्वेषणोपचारसूच्यौषधस्य अथ कोरोनानुरूपव्यवहारस्य 5 सूत्रीय रणनीतौ अनारतम् अवधानता भवेत्।
कोविड-19 महामार्याः समाह्वानानां प्रभाविरीत्या उन्मूलनाय उक्ताः पदक्रमाः आवश्यकाः समुदीरिताः। विदेशमन्त्री एस जयशंकरेण इटली देशस्य माटेरा नगरे G20 देशानां वैदेशिकमन्त्रिणां विकासमन्त्रिणां च उपवेशने समकालिकसमस्यासु विचाराः प्रस्तुताः। तेनोक्तं यत् कोरोना संक्रमणस्य प्रभावः विश्वे दरिद्रतां रोगान् च प्रतिकरणे अभवत्। एतेन वैश्विकविकासलक्ष्यं नितान्तं गतप्रायं वर्तते, तथा च नैकेषु क्षेत्रेषु संवेदनशीलता संवर्धितास्ति। डॉक्टर जयशंकरेण उक्तं यत् भारतम् अद्य सर्वप्रकारगतिविधिषु अग्रिमस्थाने वर्तते, तथा च 80 कोटिसंख्याकेभ्यः नागरिकेभ्यः खाद्यान्नम् उपलम्भयति। सः उक्तवान् यत् आजीविका, स्वास्थ्यम्, आभासीय प्रगतिः, जलवायु सम्बन्धीनि कार्याणि अधुना नवविकासस्य प्राथमिकताः भवेयुः। विदेशमन्त्रिणा खाद्यसुरक्षायै महत्त्वप्रदानाय इटली देशस्य प्रशंसा कृता। अमेरिकायाः प्रतिनिधिसभया कोरोना विभीषिकायाः द्वितीयतरङ्गविरुद्धं स्वसङ्घर्षे भारतेन सह ऐक्यम् अभिव्यक्तमस्ति, तथा च प्रस्तावमेकं पारितं कृत्वा बाइडेन् प्रशासनं भारताय सद्यः कोविड साहाय्यं प्रदातुम् आग्रहं कृतम्। अमेरिका सांसदः बैड शेरमैन स्टीव चाबोट द्वारा प्रस्तावितं द्विदलीय प्रस्तावस्य 41 सह प्रायोजकाः आसन्। तेषाम् अभिमतं यत् यदा अमेरिका देशे कोविड संक्रमणस्य स्थितिः अत्यन्तं गंभीरा आसीत् तदा भारतेन अमेरिका प्रशासनस्य अनुरोधेन केषाञ्चित् अत्यावश्यकचिकित्सोपकरणानां निर्यातप्रतिबन्धः निरस्तीकृतः आसीत्। प्रस्तावे इदम् उल्लिखितं यत् भारते औषधोद्योगाः विभीषिकायाः वैश्विकसमाधाने विशेषरूपेण एशिया, अफ्रीका, लैटिन अमेरिकायाः कृते महत्वपूर्णः अंशः वर्तते। विम्बल्डन् प्रतिस्पर्धायाः प्रथमे चक्रे अमेरिकायाः वरिष्ठ महिला टेनिस् क्रीडिका सेरेना विलियम्स् पराजितवती। विम्बल्डन् स्पर्धायां प्रथमे चक्रे मंगलवासरे सेरेना विलियम्स् बहिर्गता। बेलारूस् देशस्य अलेक्सान्द्रा सास्नोच्विच इत्यनया सह स्पर्धायाः प्रथमे अवसरे 7 वारम् एकल विम्बल्डन् विजयेत्री सेरेना विलियम्स् क्षताहता अभवत्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।